ओम श्री गणेशाय नमः। श्री ऋणमोचन महागणपति स्तोत्रम। स्मरामि देव देवेशं वक्रतुंडम महाबलम षडक्षरं कृपा सिंधुम नमामि ऋणमुक्तये। एकाक्षरं होकदंतम एकं ब्रह्म सनातनम एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शंभो नमामि ऋणमुक्तये। कृष्णांबरं कृष्णवर्णं कृष्णगंधानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्तांबरं रक्तवर्णं रक्तगंधानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीतांबरं पीतवर्णं पीतगंधानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्रांबरं धूम्रवर्णं धूम्रगंधानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। फालनेत्रं फालचंद्रं पाशाकुशधरं विभुं चामरालंकृतं देवं नमामि ऋणमुक्तये। इदं त्वरणहरं स्तोत्रं संध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। स्मरामि देव देवेशं वक्रतुंडं महाबलं षडक्षरं कृपा सिंधुं नमामि ऋणमुक्तये। एकाक्षरं होकदंतम एकं ब्रह्म सनातनम एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शंभो नमामि ऋणमुक्तये। कृष्णांबरं कृष्णवर्णं कृष्णगंधानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्तांबरं रक्तवर्णं रक्तगंधानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीतांबरं पीतवर्णं पीतगंधानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्रांबरं धूम्रवर्णं धूम्रगंधानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। फालनेत्रं फालचंद्रं पाशाकुशधरं विभुं चामरालंकृतं देवं नमामि ऋणमुक्तये। इदं त्वरणहरं स्तोत्रं संध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। स्मरामि देव देवेशं वक्रतुंडं महाबलं षडक्षरं कृपा सिंधुं नमामि ऋणमुक्तये। एकाक्षरं होकदंतम एकं ब्रह्म सनातनम एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शंभो नमामि ऋणमुक्तये। कृष्णांबरं कृष्णवर्णं कृष्णगंधानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्तांबरं रक्तवर्णं रक्तगंधानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीतांबरं पीतवर्णं पीतगंधानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्रांबरं धूम्रवर्णं धूम्रगंधानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। फालनेत्रं फालचंद्रं पाशाकुशधरं विभुं चामरालंकृतं देवं नमामि ऋणमुक्तये। इदं त्वरणहरं स्तोत्रं संध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। स्मरामि देव देवेशं वक्रतुंडं महाबलं षडक्षरं कृपा सिंधुं नमामि ऋणमुक्तये। एकाक्षरं होकदंतम एकं ब्रह्म सनातनम एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शंभो नमामि ऋणमुक्तये। कृष्णांबरं कृष्णवर्णं कृष्णगंधानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्तांबरं रक्तवर्णं रक्तगंधानुलेपनं
रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये फालनेत्रं फालचन्द्रं पाशाकुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं त्वरणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं होकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये फालनेत्रं फालचन्द्रं पाशाकुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं त्वरणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं होकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये फालनेत्रं फालचन्द्रं पाशाकुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं त्वरणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं होकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये फालनेत्रं फालचन्द्रं पाशाकुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं त्वरणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं
नमामि ऋणमुक्तये एकाक्षरं होकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये फालनेत्रं फालचन्द्रं पाशाकुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं त्वरणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं होकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये फालनेत्रं फालचन्द्रं पाशाकुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं त्वरणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं होकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये फालनेत्रं फालचन्द्रं पाशाकुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं त्वरणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं होकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये
धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये फालनेत्रं फालचन्द्रं पाशाकुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं त्वरणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति इति श्री ऋणमोचन महागणपति स्तोत्रम संपूर्णम्।